अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर। अथ श्रीमन्नारायणीयं षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोधमनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चाप कन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषा पुष्पोत्करान् प्रववुरुष्णुनुवः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाशमम ध्यवात्सीः शक्रोद्धकेशमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलया निलबन्धुशाली कान्ताकटाक्षविशिखै विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्प मुदीक्ष च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसन्त्विह जुषध्विमिति ब्रुवाण त्वौ विस्मयेन परितस्तुवताम खैषां प्रादर्शयस्व परिचारककात राक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वत्दासिका परिमलैः खिलमोहमापुः दत्ता त्वया जगृहुस्त्रपयैव सर्वा गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमाममर्षात् एवं प्रशान्तरमणीय तरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोऽन्धः नात्यद्रुतस्त्वयि च कष्टमशान्तिरासीत् एनौ व्यरुन्ध्वसभवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताव्यमानेत् क्रुद्धेशमर्दितमक्वः सकृत्वशीर्षः देवप्रसादितहरादत्फलभजीवः त्वत्पूरितः क्रतुवरः
पुनरापशान्तिम् सत्वं प्रशान्तिकरप्रापि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं सप्तदशं दशकं भुवचरितवर्णनम् उत्तानपादनृपतेर् मनुनन्दनस्य जाया बभूव सुरुचेर्नितरामभीष्टा अन्यासु नीतिरिति भर्तृरनादृतासौ त्वामेव नित्यमगतिः शरणं गता भूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा भुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति तारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंसा आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्ष सम्पुष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदयेन करीङ्गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत् तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत् करुणाद्रचेता त्वद्रूपचिद्रसनिलीनमते पुरस्तात् आविर्बभूविभ विभो गरुडाधिरूढः त्वद्दर्शन प्रमद भारत रङ्गितं तं भृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तत्तादरेण तावद्विबोध्वविमलं प्रणुवन्तमेनम् आभाषथा त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूय सर्वोत्तरं ध्रुवपदं विनिवृत्तीनम् इत्युच्युषे त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो न गिरिमुपेता रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यत्रेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्भुवपदे मुदितो यमास्ते एवं स्वभृत्य जनपालनलोल धीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये भुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम्
नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथिततमतिः स राजवर्या त्वत्पादे निहितमना वनं गतोऽभूत् पापोऽपिक्षितकलपालनाय वेनः पौराध्येनुपिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन् न्यरोत्सीत् सम्प्राप्ते हितकथनाय तापसौभे मत्तोऽन्यो भुवनपतेर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाघ्नौशलभदशामनाय वेनः तन्नाशात् फलजनभीर्मुखैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघ्ये परिमथिता दत्तोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासि विख्यातः पृथुरिति तापसोपदिष्टैः सूताध्यैः परिणुतभावि भूरिवीर्यः वेनाढ्या कबलितसम्पदं धरित्रीम् आक्रान्तन्निजधनुषा समाम कार्ष्येः भूयस्तान्निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदु हस्त्वम् आत्मानयजति मह्यैस्त्वयित्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालूषतमख एत्यनीच वेषः हृत्वाश्वन्तव तनयात् पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्ध्वाने कमलभवे क्रतोत्समाप्तौ साक्षात् त्वं मधुरिपुमैक्षधा स्वयं स्वम् तत्तौ वरमुपलभ्य पत्नीमेकां गङ्गां ते विहितपदः कदापि देवः सत्रस्थं मुनिनिवहं हितानि शंसन् ऐच्छिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तातृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वात गेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीये एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथुस्तु नप्ता पृथुधर्म कर्मठः प्राचीनबर्हेर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसस्तुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्
तपस्या विरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमितं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्त तमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसाद मीश्वियान् बभूव कालोद्भुवन् शीघ्रता तपोभिरेषामतिमात्र वर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मता ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाफपतगेन्द्रवाहनः विराजिचक्रादिवरायुधां शुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्तावदया च तामपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां तया रमध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु च नाच्च मां प्रयास्यध्येतिन्यगतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुद्धा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलभया धिया अवापुरानन्दपदं तद्भावितः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते